ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। वयं गतपाठे यद्यत् पठितवन्तः तदेकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अचसन्धिप्रकरणे भवामः वयं। तत्रापि तस्य प्रकरणस्य 17 पाठः गतपाठः अस्माभिः सम्पादितः। अस्मिन् पाठे अस्माभिः यद्यत् पठितं तद् एकवारं स्मर्यते। संयोगान्तस्य लोपः इत्यत्र सूत्रे अन्तग्रहणं किमर्थं तत्र कुतः इति चेत् पदस्य इति अधिकारः आयाति। अतः तेन सह विशेष्य विशेषणभावसम्बन्धम् उत्पाद्य संयोगान्तं यत् पदं तदन्तस्य लोपः स्यात् इति अर्थः प्राप्यतेव खलु। अतः संयोगस्य लोपः इत्येव वक्तव्यं। संयोगान्तस्य लोपः इति सूत्रं कुतः? तर्हि तत्र केषाञ्चन विदुषां मतं पुरस्कृत्य व्याख्यात्रा उपस्थापितं यत् केचन अत्र सुदृशत्प्रासादः इत्यत्र पूर्वपदं सुदृशत् इति वर्तते, यत् तस्य अन्त्यस्य तकारस्य लोपो मा भूत्। अतः तदर्थं संयोगान्तौ यस्य इति विग्रहः अपेक्षितः। स च विग्रहः अन्तग्रहणेन सूत्रकारेण ज्ञाप्यते इति कथयन्ति केचन विद्वांसः प्रौढमनोरमायां दीक्षितादयः। परन्तु शब्दरत्नव्याख्यासु तु हरिदीक्षितादिभिः तन्मतं दूषितं, नाम तथा नास्ति। अत्र वस्तुतः प्रयोजनान्तरेणापि सुदृशत्प्रासादः प्रकारान्तरेणापि सुदृशत्प्रासादः इत्यादीनां प्रयोगाणां सिद्धिः भवितुम् अर्हति। तत्र अन्त्यस्य तकारस्य लोपः वारयितुं शक्यते। अतः अत्र तु यः वर्तते अन्तग्रहणं यद् वर्तते तत्तु स्पष्टतार्थमेव इत्युक्तम्। ततः अग्रे अस्माभिः संयोगान्तलोपस्य तत्र प्रतिषेधः कश्चन पठितः, यणः प्रतिषेधो वाच्यः इति। तदनन्तरम् अस्य सुदधय उपास्यः इत्यत्र यकारस्यापि द्वित्वं भवतु तदर्थं यणोमयो द्वे वाच्ये इति वार्तिकस्य आरम्भः कृतः। तत्र मयः इति पञ्चमी, यणः इति षष्ठी, एवं रीत्या द्वयोः पदयोः विभक्तिनिर्देशः कृतः। किञ्च प्रकारान्तरेण नाम पक्षान्तरमपि तत्र वर्तते। अर्थात् मयः इति पञ्चमी, मयः इति षष्ठी, यणः इति पञ्चमी इत्यपि कश्चन पक्षः वर्तते। तं पक्षमादाय तु अन्येषां रूपाणां सिद्धिः भविष्यति। तत्तु अग्रे अस्माभिः पठिष्यते। अतः एवञ्च धकारस्य यकारस्य च द्वित्वस्य विकल्पात् आहत्य चत्वारि रूपाणि अत्र उपलब्धानि भवन्ति इत्यर्थः। तत्र सुध्युपास्यः इत्यत्र चत्वारि रूपाणि कथं भवन्ति तत्सर्वम् अस्माभिः दृष्टं। ततः मध्वरिः इति अपि प्रयोगः साधितः। तत्र च उकारस्य व इत्येव आदेशः भवति, नान्यः इति अस्माभिः तत्र स्थानसाम्यात् वा अथवा यथासङ्ख्यपरिभाषया वा, स्थानेन्तरतमः इति परिभाषया वा यथासङ्ख्यपरिभाषया वा तत्र वकारादेशः भवति इति अस्माभिः प्रतिपादितं। किञ्च यत्किञ्चित् स्थानसाम्यमादायापि वकारः तत्र भवति। यद्यपि उकारः ओष्ठस्थानिकः, वकारस्तु न केवलः ओष्ठस्थानिकः अपि च दन्तस्थानिकोऽपि इति। अतः यत्किञ्चित् स्थानसाम्यमादाय अपि अत्र आदेशो भवति इति अस्माभिः तत्र परिभाषाप्रकरणे पठिता व्यवस्था अत्र स्मृता चेतास्तोता इत्यादिषु।
या व्यवस्था पठिता आसीत् सा। तदनन्तरम् अत्र धात्रंशः इति प्रयोगः साधितः। धातुः अंशः धात्रंशः इति। तत्र तकारस्य तु द्वित्वं कृतं, परन्तु यः रेफः वर्तते तस्य तु द्वित्वं न भवति। तच्च अचोरहाभ्यां द्वे इति सूत्रे अस्माभिः ज्ञास्यते इत्यपि उक्तमेव, तत्रैव च वयं द्रक्ष्यामः। एवं किल, क्व धात्रंशः इत्यत्र। अतः एव तत्र किं कथितवान् व्याख्याता, अत्र तकारस्यैव द्वित्वं न तु रेफस्य इति अनुपदमेव वक्ष्यते अचोरहाभ्यां द्वे इत्यत्र। अतः अस्याः पङ्क्तेः नाम व्याख्यायाः एतस्याः पङ्क्तेः समन्वयनम् अग्रे भविष्यति। सद्यः एषा पङ्क्तिः अस्माभिः पुनः अत्र आगत्य द्रष्टव्या भविष्यति इति गतपाठे अपि उक्तम्, अधुना पुनरपि उच्यते। यतः अचोरहाभ्यां द्वे इत्यत्र अस्ति कश्चन विशेषः, तत्र शास्त्रार्थः करिष्यते। ततः परमेव एषा पङ्क्तिः पूर्णतया स्पष्टा भवितुम् अर्हिष्यति। ततः परम् अस्माभिः अग्रे इदानीं पठनीयं वर्तते। एतावन्तः विषयाः अस्माभिः गतपाठे पठिताः। तदधुना 18 पाठः अस्य अच्सन्धिप्रकरणस्य भवत्यारब्धः। लाकृतिः इति नाम इति प्रयोगः साधनीयः वर्तते। तत्रापि केचन विशिष्टाः विचाराः अग्रे कृताः वर्तन्ते, ते अस्माभिः श्रोतव्याः। तत्र लुवर्णस्य आकृतिरिव आकृतिः यस्य इति विग्रहः क्रियते, अथवा लृ आकृतिः अथवा लाकृतिः आकृतिः न लाकृतिरिव आकृतिः यस्य इति विग्रहः क्रियते। सप्तम्युपमानपूर्वपदस्योत्तरपदलोपश्च इति वार्तिकेन बहुव्रीहिसमासः अत्र ज्ञातव्यः। तच्च वार्तिकं वयं विस्तरेण बहुव्रीहिप्रकरणे पठिष्यामः। पूर्वं तस्य वार्तिकस्य संज्ञाप्रकरणे क्वचित् अस्माभिः स्मरणं कृतम् अस्ति, कस्याश्चित् पङ्क्तेः व्याख्यानावसरे। परन्तु सद्यः एतस्य वार्तिकस्य अवगमनस्य अपेक्षा नास्ति, परन्तु मध्ये मध्ये श्रवणं यदि भविष्यति तर्हि बहुव्रीहिसमासपर्यन्तं तत्र अस्य विषयस्य पौनःपुन्येन यदा श्रवणं जायमानं भविष्यति तदा बहुव्रीहिसमासे यदा वयम् एतद् वार्तिकं पठिष्यामः तदा तत्र इदं वार्तिकं सुपरिचितम् इव अस्माकं पुरतः उपस्थितं भविष्यति। सरलतया च कश्चन बोधः उपस्थितः भवति। अथवा अधुनैव तत्र बहुव्रीहिसमासं गत्वा तत्र इमाः पृष्ठसङ्ख्याः लिखन्तः भवन्तु फुट्नोट् मध्ये। नाम अस्मिन् पृष्ठे मया अस्य वार्तिकस्य किञ्चन उदाहरणम् अथवा कस्मिंश्चित् विग्रहे चर्चा श्रुता आसीत्, अतः तत्र मया पुनः गत्वा द्रष्टव्यम्, अतः तत्र गत्वा पृष्ठसङ्ख्यां लिखन्तु तावदेव। यदा तत्प्रकरणे भवन्तः तद्वार्तिकं पठिष्यन्ति पुनः अत्र आगत्य पश्यन्ति यदि विषयः पूर्णतया स्पष्टतां गच्छति भवतु। अन्यथा सद्यः एतत् त्यक्तुमपि शक्यते, नास्ति अपेक्षा। आवश्यकता वर्तते अस्माकं ल आकृतिः अनयोः यणसन्धिः कर्तव्यः वर्तते। नाम लाकृतिः इति यणसन्धियुक्तः प्रयोगः तत्र साधनीयः वर्तते इत्यर्थः। अस्तु, ततः अग्रे कथयति। अत्र आकारे परे लुवर्णस्य दन्तस्थानसाम्यात् प्रथमाधिकरणे कारणाभावाच्च तस्य वकारः एवास्तु इति। अत्र किञ्चित् पङ्क्तेः पाठः दुष्टः जातः वर्तते। येषां हस्ते
मोतिलाल् बनारसिदास् प्रकाशनं वर्तते तस्य 70तमे पृष्ठे। अत्र पङ्क्तौ कथं पाठः कर्तव्यः तद् अहं वदामि, ध्यानेन शृण्वन्तु, ततः परमेव अत्र अवगमनं भविष्यति। अन्यथा नितान्तम् अत्र लुप्तस्य पाठस्य कारणात् भ्रमः भविष्यति। वदामि, अत्र आकारे परे लुवर्णस्य दन्तस्थानसाम्यात् एतावत्पर्यन्तं पश्यन्ति खलु भवन्तः? यावत् मया अधुना पठितं तावत्पर्यन्तं भवन्तः दृष्टवन्तः। तदनन्तरं तत्र मध्ये किमपि नास्ति, साक्षात् अग्रे किमस्ति, प्रथमातिक्रमणे, नाम वाक्यपरिसमाप्तिः नास्ति। कस्मात् अनन्तरं? साम्यात् इति एतत् पदानन्तरं वाक्यपरिसमाप्तिर्नास्ति। अतः अत्र वाक्यपरिसमाप्तिः कर्तव्या वर्तते, परन्तु कस्यचित् पदस्य योजनेन सा वाक्यपरिसमाप्तिः भविष्यति। एवं तर्हि किं पदमत्र योजनीयम् इति चेत् लकारः इति योजनीयः, इति पदं योजनीयं। तर्हि पुनः पठामि अहं पदं, कथमत्र वाक्यं पुनः पठामि, कथं वाक्यं भवति, कुतः आरभ्य क्व यावत्। ध्यानेन इतः पश्यन्तु। अत्र आकारे इत्यतः पङ्क्तिं पश्यन्तु। वदामि, अत्र आकारे परे लुवर्णस्य दन्तस्थानसाम्यात् लकारः, तदनन्तरं पूर्णविरामम् अत्र स्थापयन्तु। नाम भवन्तः एव अङ्कन्या अधः एवं तत्र लकारः इति विलिख्य तदनन्तरं पूर्णविरामं स्थापयन्तु। एतावत्पर्यन्तमत्र एकं वाक्यं भवति, लुप्तः च कश्चन अत्र पाठः वर्तते इति अहं केन आधारेण वदन्नस्मि इति चेत्, मया 4 अन्येऽपि पाठाः दृष्टाः। एतं पाठं विहाय अन्यत्रापि 4 पुस्तकेषु बालमनोरमायाः पाठः लक्षितः। तत्र एवं वाक्यं नास्ति यथा अत्र वर्तते, तत्र तथा वाक्यम् अस्ति यथा अहं परिष्कृत्य इदानीं भवतां कृते सूचयन् अस्मि। नाम तत्र सङ्गतं पाठं दृष्ट्वा अहं भवतां कृते यत् सूचयन् अस्मि तथा तत्र पाठः वर्तते। अतः कथं पाठः कर्तव्यः? अत्र आकारे परे लुवर्णस्य दन्तस्थानसाम्यात् लकारः इति अग्रे योजयन्तु। अग्रेपि पाठः अत्र त्रुटितः वर्तते। नाम अग्रे किमस्ति? प्रथमातिक्रमणे इत्यतः पूर्वमपि अत्र किमपि योजनीयं, यच्च अन्येषु पाठेषु दृश्यते। किं योजनीयं तत् कथयामि। प्रथमातिक्रमणे इत्यतः पूर्वं यद् योजनीयं तद् एवं भवति, न च दन्तस्थानसाम्यात् इति योजयन्तु तत्र। नाम पूर्वं पूर्णविरामः स्थापितः खलु, लकारः इति योजयित्वा तदनन्तरम् एतद् योजयन्तु। क्षन्तव्यः, न च दन्तस्थानसाम्यात् इति अत्र योजनीयं। तदनन्तरम् अग्रे प्रथमातिक्रमणे, नाम यद् अस्ति एव अत्र प्रथमातिक्रमणे कारणाभावात् तस्य वकारः एव अस्तु इति। नाम इतः कश्चन पूर्वपक्षः आरब्धः वर्तते। अतः कथम् अस्याः पङ्क्तेः आरम्भः भवति? न च दन्तस्थानसाम्यात् प्रथमातिक्रमणे कारणाभावाच्च तस्य वकारः एव अस्तु इति अस्माभिः द्वितीया पङ्क्तिः इतः पठिष्यते। परन्तु वयम् इतः पूर्वं यः भग्नः पाठः अस्माभिः अधुना समीकृतः तदुत्तरम् अत्र प्रथमा पङ्क्तिः या अस्माभिः दृष्टा तस्याः समन्वयनम् इदानीं क्रियते। अतः इतः परम् अहम् अधुना परिष्कृतं पाठमादाय व्याख्यानं करोमि। अतः परिष्कृते पाठे बुद्धिं कुर्वन्तु। किं कथयति? अत्र आकारे परे लुवर्णस्य दन्तस्थानसाम्यात् लकारः, नाम लु आकृतिः इत्यवस्थायां लु एतस्मात् आवरणः यदा परतः भवति तदा तादृश आवरणे परतः अस्य लु इत्यस्य स्थाने लकारः भवति। कुतः? दन्तस्थानसाम्यात्। यतः लुतुलसानां दन्ताः इत्युच्यते किल। अतः दन्तस्थानसाम्यात् अत्र लु इत्यस्य ल इति व्यञ्जनं भवति। ल किञ्चिदेव उच्चारणभेदः अस्ति, स च उच्चारणभेदः अस्माभिः उच्चारणस्थानसन्दर्भे एव स्पष्टीकृतः।
समीचीनं। तर्हि किमुक्तम् अत्र आकारे परे लुवर्णस्य दन्तस्थानसाम्यात् लकारः नाम लकारः भवति। अस्तु, तर्हि रूपं सिद्धं खलु। ल आकृतिः नाम ल इति व्यञ्जनं, व्यञ्जनभूतः लकारः, सः कस्य स्थाने जातः? ल इत्यस्य स्थाने। अतः ल आकृतिः लाकृतिः इति रूपं सिद्धं भवति। समीचीनम्। इदानीम् अग्रे अत्र कश्चन पूर्वपक्षः, तदनन्तरं तस्य समाधानम्। लाकृतिः इत्यत्र यावान् विशेषः सः तु समाप्तः, नाम यणकर्तव्यः समाप्तं। यणरूपेण ल इति व्यञ्जनम् अत्र ल इति वर्णस्य स्थाने आगतम्, अतः लाकृतिः इति रूपं सिद्धम्। अधुना अत्र यः सैद्धान्तिकः कश्चन पक्षः सः विचार्यते। अस्तु, आम्, किं कथयति अग्रे पश्यन्तु। नाम यः पाठः मया सम्यक् कृतः अधुना अथवा कारितः, तत्पाठमादाय पङ्क्तिं पठामि। अस्तु, न च दन्तस्थानसाम्यात् प्रथमाधिकरणे कारणाभावाच्च तस्य वकारः एवास्तु इति। इदानीं पङ्क्तेः समन्वयनादपि पूर्वम् अत्र कश्चन विषयः उच्यते। तत्र इकवर्णाः के? इ उ ऋ लृ। यणवर्णाः के? य व र ल। य व र ल, एवं खलु। तर्हि तत्र लृवर्णस्य उच्चारणस्थानं दन्तः, तस्य स्थाने यः आदेशः आगच्छति लकारः, लकारभूतं व्यञ्जनं, तस्यापि उच्चारणस्थानं दन्तः। परन्तु य र ल, य र व ल, एवं खलु। य व र ल इति यण प्रत्याहारे वर्णाः एवं खलु अन्तर्भवन्ति। य व र ल, एवं किल। तत्र द्वितीयः अस्ति वकारः, चतुर्थः अस्ति लकारः, एवं खलु। तर्हि यथा लकारेण सह दन्तसाम्यम् अस्य ल इति स्वरस्य वर्तते, तद्वत् यणवर्णेषु तत्र वकारस्यापि स्थानसाम्यम् एतेन ल इति स्वरेण वर्तते खलु, वा न वा? पूर्णतया न स्यात्, यत्किञ्चित् साम्यं तु अस्ति एव किल। वकारस्य दन्तोष्ठं लितुलसानां दन्ताः। तर्हि यत्किञ्चित् स्थानसाम्यमादाय वकारः एव अस्तु इत्युच्यते। कुतः? पुनः इदानीं पङ्क्तिं पठामि। न च दन्तस्थानसाम्यात्, नाम दन्तस्थानसाम्यं केन सह वर्तते? लकारेण, लव्यञ्जनेन सह तु वर्तते एव, परन्तु वकारेण सह अपि वर्तते। अतः अग्रे कथयति प्रथमातिक्रमणे कारणाभावाच्च, नाम यणवर्णेषु प्रथमः कः वर्तते? नाम उभयोः मध्ये प्रथमः कः वर्तते? उभयोः नाम कयोः? तत्र वकारे लकारे च प्रथमः कः वर्तते? प्रथमः वर्तते वकारः, एवं खलु। यद्यपि चतुर्षु तु प्रथमः कः वर्तते? यकारः, द्वितीयः कः वर्तते? वकारः, तृतीयः कः वर्तते? रेफः, चतुर्थः कः वर्तते? लकारः। परन्तु दन्तस्थानसाम्यात् यत्किञ्चित् साम्यात् वा अस्य ल स्वरस्य स्थाने यौ प्राप्तौ तयोः प्रथमः कः वर्तते इति चेत् वकारः एव वर्तते, एवं खलु। यत्किञ्चित् स्थानसाम्यम् आदाय वा तत् प्राप्तं स्यात्, परन्तु वकारः एव प्राप्तः अस्ति, एवं किल। अतः प्रथमातिक्रमे, नाम तं प्रथमम् अतिक्राम्य द्वितीयस्य लकारस्य एव ग्रहणं कर्तव्यम् इत्यत्र किमपि विशिष्टं कारणं नास्ति, अथवा प्रतिषेधादिकं नास्ति, एवं खलु।
अतः प्रथमातिक्रमण नाम न च न दन्तस्थानसाम्यात् प्रथमातिक्रमणे कारणाभावाच्च तस्य वकारः एव अस्तु, नाम वकारः एव अस्य लृ स्वरस्य स्थाने भवतु इति न च वक्तव्यम् इति पङ्क्तेः आरम्भः कृतः वर्तते। नाम एवं रीत्या न वक्तव्यं। तर्हि किमर्थं न वक्तव्यम् अग्रे कथयति सः। न इति न च वाच्यम् इति वदिष्यति अग्रे, परन्तु स्वकीयं पक्षम् इतोपि दृढीकुर्वन् वदन्नस्ति पूर्वपक्षी अत्र अग्रे किम् आन्तरतम्ये यत्किञ्चित् स्थानसाम्यस्य प्रयोजकतायाः, नाम आन्तरतम्ये कर्तव्ये तु यत्किञ्चित् स्थानसाम्यमपि स्वीक्रियते एव किल। अतः एव अग्रे पश्यतु, अग्रे किं कथयति, मध्वरि इत्यत्र उक्तत्वात् खलु। नाम मध्वरि इत्यत्र मधु इत्यस्य स्थाने वकारः खलु विहितः। तत्र क्व पूर्णतया साम्यं वर्तते वा न वा। उकारेण सह पूर्णतया साम्यं क्व तत्र वर्तते। उकारस्य तु उच्चारणस्थानम् ओष्ठौ, तस्य स्थाने यः आगच्छति वकारः सः किं केवलः ओष्ठस्थानवान् वा न खलु, सः तु दन्तोष्ठस्थानवान्। अतः तत्र कथयामः अस्तु यत्किञ्चित् स्थानसाम्यमपि तत्र आन्तरतम्ये कार्ये कर्तव्ये गृह्यते। तथा चेत् अत्रापि तर्हि यणवर्णेषु यः द्वयोः प्राप्तयोः प्रथमतया यः प्राप्तः वर्तते कः व इति दन्तस्थान साम्यात् यत्किञ्चित् दन्तस्थानसाम्यं पुरस्कृत्य यः व इति वर्णः प्राप्तः वर्तते सः एव अत्र लु वर्णस्य स्थाने अपि भवतु इति न च वाच्यम् अग्रे कथयति। इति वाच्यम् इत्यस्य अन्वयः क्व न च इति यद्वाक्यम् अस्माभिः आरब्धव्यम्। इति न च वाच्यं नाम एवं रीत्या न वक्तव्यं। यद्यपि भवता याः शङ्काः उपस्थापिताः ताः युक्ताः एव सन्ति, अङ्गीकुर्मः, परन्तु ततः इतोपि भवता अग्रे ज्ञातव्यं वर्तते, नाम किमर्थमत्र वकारः न भवति इति। सर्वादौ तु वकारः यदि स्यात् तर्हि लाकृतिः प्रयोगः न स्यात्। कः प्रयोगः स्यात्? वाकृतिः इति प्रयोगः स्यात्। नाम वकारः लृ वर्णस्य स्थाने आगच्छेत्। स तु प्रयोगः नेष्टः, प्रयोगस्तु लाकृतिरित्येव इष्टः इति कृत्वा ये पक्षाः अत्र यस्तर्कः अत्र पूर्वपक्षिणा उपस्थापितः तथा न वाच्यम् इत्युच्यते। किमर्थं न वाच्यं तत्र इदानीम् अग्रे क्रियते प्रतिपादनम्। एतावता पूर्वपक्षी किम् अत्र वक्तुम् इच्छति इति यदि स्पष्टं तर्हि अग्रिमस्य विचारस्य स्पष्टीकरणाय तु नास्ति क्लेशः। एवं किल। तर्हि तत्र कथयति अत्र हि चत्वारो यणाः यवरलाः विधेयाः इति। एवं किल। इकः स्थाने यण् स्यात्, यणि अपि चत्वारः खलु प्राप्यन्ते, ततः वयं वदामः स्थानेन्तरतमः प्रसङ्गे सति सदृशतम आदेशः स्यात् इति। परन्तु समस्या का जाता वर्तते, स्थानसाम्यं द्वाभ्यां सह वर्तते। लकारेण सह अपि वर्तते, वकारेण सह अपि वर्तते। कस्य? लुवर्णस्य। लितुलसानां दन्ताः अस्तु, लकारेण सह पूर्णतया अस्ति, अङ्गीकुर्मः, परन्तु वकारेण सह अपि वर्तते। वकारस्य स्थानसाम्यं न्यूनम् अस्ति इति अतः वकारः न प्रवर्तते इति वक्तुं न शक्नुमः। कुतः? यदि एवम् अत्र वदिष्यामः तर्हि मधु अरि इत्यत्रापि उकारस्य स्थाने वकारः न स्यात्। कुतः? पूर्णतया साम्यं नास्ति, यत्किञ्चित् साम्यम् अस्ति। अपि च उभयोः अनयोः प्राप्तयोः प्रथमस्य तत्र प्राप्तिः न भवतु, प्रवृत्तिः न भवतु इत्यत्र कारणं किमपि न दृश्यते। कारणं सद्यः इदमेव वर्तते, नाम अपेक्षितं लक्ष्यं यद्वर्तते तन्न सेत्स्यति। शास्त्रीयं निषेधपरकं कारणं न दृश्यते इति एतावान् विषयः पूर्वपक्षिणा अत्र अस्माकं पुरतः उपस्थापितः वर्तते। एवं किल। तत्र अग्रे कथयति, आदौ तु उक्तवान् अत्र हि चत्वारः यवरलाः विधेयाः। तदनन्तरं कथयति तत्र वकारविधिः उकारे ओष्ठस्थानसाम्यात् निस्सपत्नः सावकाशः इति। भोः इतः अग्रे समाधानं शृणोतु।
तत् समाधानम् एवम् अस्ति इति उच्यते पूर्वपक्षिणः कृते। नाम अत्र यः वकारविधिः वर्तते, क्व यणि, यण् खलु अत्र विधीयते अस्माभिः, अतः तत्रापि यणि अपि यः वकारविधिः वर्तते सः वकारविधिः ओष्ठस्थानसाम्यात् निस्सपत्नः, एवं खलु। नाम तत्र निर्गतः सपत्नः यस्मात्, सपत्नशब्दः शत्रुवाचकः, एषः निस्सपत्नः वर्तते। कः? वकारविधिः। नाम तस्य यः कोऽपि शत्रुः नास्ति। क्व निस्सपत्नः सावकाशः। किमुक्तवान्? वकारविधिः क्व निस्सपत्नः सावकाशः वर्तते, अर्थात् उकारे, वकारविधिः उकारे ओष्ठस्थानसाम्यात्, एवं खलु। उकारस्यापि ओष्ठस्थानवत्वं वर्तते, वकारस्यापि ओष्ठस्थानवत्वम् अपि अस्ति। दन्तस्थानत्वं तु अस्ति एव, ओष्ठस्थानत्वम् अपि अस्ति। परन्तु तत्र उकारे यदा एतेन वकारेण भाव्यं, तर्हि तेन सह तस्य कोऽपि, नाम तत्र अन्यः कश्चन तत्र प्राप्यमाणः नास्ति, तस्य कोऽपि शत्रुः, तस्य कोऽपि सपत्नः तत्र न प्राप्यमाणः वर्तते। यथा लाकृतिः इत्यत्र तस्य शत्रुः अस्ति अन्यः। कः? लकारः, लकारव्यञ्जनं तस्य शत्रुभूतं वर्तते, एवं खलु। यतः तस्य सविधे पूर्णसाम्यं वर्तते, अस्य सविधे यत्किञ्चिदेव साम्यं वर्तते इत्यर्थः। अतः परन्तु उकारे, नाम मधुवरि इत्यत्र तु यणं कर्तुं तत्र यः कोऽपि अन्यः शत्रुः उपस्थितः नास्ति, अतः अयं वकारविधिः तत्र सावकाशः वर्तते। नाम अस्य कृते तत्र सुखेन अवकाशः वर्तते, तत्र केनापि सह अस्य युद्धमेव नास्ति, एवं खलु। कथयति अग्रे, तत्र लकारस्य दन्तरूपस्थानभेदात् अप्राप्तेः, नाम तत्र लकारः न प्रवर्तते। कुतः निस्सपत्नः अस्ति सः तत्र? कुतः? यतः तस्य शत्रुः यः वर्तते लकारः, सः लकारः उकारे वकारविधौ कर्तव्ये न प्राप्नोति। कुतः न प्राप्नोति? यतः उकारस्य तु उच्चारणस्थानं दन्ताः नास्ति एव, एवं किल। तस्य तु उच्चारणस्थानं नैव, लकारस्य उच्चारणस्थानं दन्ताः इति अस्ति, परन्तु उकारस्य उच्चारणस्थानं दन्ताः नास्ति इति कृत्वा तत्र लकारस्य प्राप्तिरेव न भवति। अतः तत्र एषः सुखेन सावकाशः वर्तते, लब्धावकाशः वर्तते। कः? वकारविधिः। केन क्रियते? इको यणचि इत्यनेन क्रियते। अग्रे कथयति, लाकृतिः इत्यत्र लुवर्णे तु, लाकृतिः इत्यत्र यः लुवर्णः वर्तते खलु, एवं किल। नाम लाकृतिः इत्यत्र तु किं कथयति? लुवर्णे तु वकारः लकारश्च इति उभयमपि प्राप्तम्, एवं किल। अतः तत्र तु परस्परम् अनयोः विरोधः, मया भाव्यम् इति। यत्किञ्चित् स्थानसाम्यमादाय वकारः सिद्धः अस्ति, लकारः वदति भोः मम तु पूर्णतया साम्यम् अस्ति, अतः अहं तु पूर्णतया अस्य स्थाने आगच्छामि, एवं खलु। अतः लाकृतिः इत्यत्र लुवर्णे तु वकारः लकारश्च इत्युभयमपि प्राप्तं, नाम इति द्वयमपि प्राप्तं भवति इति। अग्रे कथयति, अत्र नाम तर्हि इदानीम् उपायः कः? उभयं प्राप्तं सत्यं, परन्तु उपायः कः? उपायः अत्र उच्यते किम्? अत्र शब्दपरविप्रतिषेधमाश्रित्य लकारविधिः परत्वात् अपवादत्वाच्च वकारविधिं बाधते इति अस्याः पङ्क्तेः आदौ सरलतया कथनं करोमि। अस्माभिः पूर्वपरनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इत्यत्र पूर्वापेक्षया परशास्त्रस्य बलीयस्त्वं भवति इति कश्चन विचारः श्रुतः। तत्र च बीजं किं भवति? तदपि अस्माभिः तत्र बीजानि अपि दृष्टानि। नाम तत्र
प्रमाणं लिङ्गं किम् अस्ति इति चेत् सूत्रकारवचनमेव लिङ्गं भवति। किं विप्रतिषेधे परं कार्यं तन्नाम तुल्यबलविरोधे सति परं कार्यं भवति इति तत्र उक्तं खलु। तर्हि तुल्यबलविरोधः यत्र द्वयोः सूत्रयोः समुत्पन्नः भवति तत्र अयं निर्णयः क्रियते, अष्टाध्यायीक्रमे परतः यस्य क्रमः वर्तते सूत्रस्य तस्य बलीयस्त्वं भवति, अतः तस्य प्रवृत्तिः भवति, अतः तत्र पूर्वापेक्षया परशास्त्रस्य बलीयस्त्वं भवति इति अस्माभिः तत्र दृष्टम्। एवं खलु, यथा सुपिच बहुवचने झल्येत् इत्यादिषु। तत्र अन्यदुदाहरणमासीत्, तद्भवन्तः स्मरेयुः एव। तद्वद् अत्रापि, परन्तु अत्र विशेषः एषः यत् अत्र सूत्रविरोधः नास्ति। अवधानं कुर्वन्तु, अत्र सूत्रविरोधः नास्ति, अत्र तु वर्णविरोधः वर्तते। तत्रापि यण् इति प्रत्याहारस्थौ द्वौ यौ वर्णौ स्तः वकारः ल इति च, अनयोः द्वयोः विरोधः वर्तते। एकः कथयति अहं पूर्ण स्थानसाम्यं भजे, अतः मया अस्य ल इत्याख्यस्य स्वरस्य स्थाने भाव्यम्। अपरः कथयति भोः मध्वरि इत्यत्र यथा यत्किञ्चित् स्थानसाम्यमादाय वकारादेशः मया तत्र भूयते, तद्वत् अत्रापि अहं यत्किञ्चित् स्थानसाम्यमादाय अस्य स्थाने भवितुम् अर्हामि इति एतेन उच्यते। एवं खलु। तर्हि अत्र द्वयोः वर्णयोः विरोधे सति अत्र नियमः क्रियते, नाम द्वयोः वर्णयोः यस्य वर्णस्य क्रमः परतः वर्तते तस्य बलीयस्त्वम् इति। एषः उच्यते शब्दपरविप्रतिषेधः इति। विप्रतिषेधे परं कार्यम् इत्येव तत्र उक्तं, सूत्रस्य एव परं कार्यं भविष्यति इति तु नोक्तं, सूत्रे तथा तु न दृश्यते। यत्र कुत्रापि तुल्यबलविरोधः जातः, विप्रतिषेधो नाम तुल्यबलविरोधः, यद्यपि अग्रे तत् सूत्रं पठिष्यते विस्तरेण इत्युक्तमेव, परन्तु तावत् भवन्तः अवगतवन्तः पूर्वम्, अधुनापि अवगन्तुं शक्नुवन्ति इति मे विश्वासः। अतः तत्र तुल्यबलविरोधे सति, नाम सूत्रयोः एव तुल्यबलविरोधः अत्र परिगण्यते इति नास्ति, वर्णगतः तुल्यबलविरोधोऽपि अत्र परिगण्यते। समीचीनं। तर्हि वर्णगते तुल्यबलविरोधे एवम् अस्माभिः निश्चयः कर्तव्यः भवति यत् तत्र द्वयोः अपि वर्णयोः परतः वर्णः कः वर्तते इति चेत् वयं पश्यामः, यण् इति प्रत्याहारे य व र ल प्रथमः वर्तते वकारः, द्वितीयः नाम परतः वर्तते, नाम अनन्तरं क्रमे आगच्छति तत्र लकारः। अतः तत्र उभयोः तुल्यबलविरोधे सति अत्र परतः यः वर्णः वर्तते तस्य एव प्रवृत्तिः भवति। अतः विप्रतिषेधे परं कार्यम् इत्यत्र शब्दपरविप्रतिषेधम् आश्रित्य वकारः भवति निवृत्तः, लकारः भवति प्रवृत्तः। तदेव स्वारस्यम् अस्याः पङ्क्तेः। पश्यन्तु, पुनः पङ्क्तिं पश्यन्ति चेत् भवताम् अवगमनं भविष्यति। किं कथयति पश्यन्तु। अत्र शब्दपरविप्रतिषेधमाश्रित्य लकारविधिः परत्वात् अपवादत्वाच्च वकारविधिं बाधते इति। परत्वमपि अस्ति, पुनः अपवादत्वमपि अस्ति। परत्वं तु साक्षात् दृश्यते एव, अपवादत्वमपि अस्ति। एवं खलु। अपवादत्वं कुतः? अपवादलक्षणं किं पठितम् अस्माभिः? येन नाप्राप्ते यो विधिरारभ्यते स तस्य अपवादः। एवं खलु। नाम वकारेणैव यत्किञ्चित् स्थानसाम्ये सिद्धे पुनः तत्र लकारः तत्र लु स्वरस्य स्थाने लकारः पुनः पठितः अथवा विहितः
सः पुनः आरब्धः नाम वकारस्य निश्चयेन तत्र प्राप्तौ सत्यां पुनरपि तत्र लकारारम्भः यणप्रत्याहारे कृतः इति चेत् कुतः सः अपवादः वर्तते कस्य वकारस्य अतः वर्णेषु अपि उत्सर्गापवादव्यवस्था वर्णेषु अपि भवति न केवलं सूत्रेष्वेव इत्यर्थः अतः अत्र वकारः निवृत्तः भवति लकारः एव प्रवृत्तः भवति तस्मात् लाकृतिः इति रूपं सिद्ध्यति अग्रे कथयति यदि हि प्रथमातिक्रमे कारणाभावादत्रापि वकारः एव स्यात् एवं खलु नाम प्रथमातिक्रमे नाम प्रथमस्य वकारस्य अतिक्रमणे कारणं नास्ति इति कृत्वा वकारः एव अत्र विधीयेत प्रथमः वकारः अस्ति द्वितीयः अत्र लकारः वर्तते लादेशे कर्तव्ये लादेशे नाम ल इति स्वरस्य आदेशे कर्तव्ये इत्यर्थः तर्हि किं स्यात् तर्हि कथयति तर्हि लकारविधिः निरवकाशः एव स्यात् यदि प्रथमस्य वकारस्य एव अत्र प्रवृत्तिः स्यात् तर्हि लकारविधिस्तु निरर्थकः यणप्रत्याहारे लकारग्रहणं तु व्यर्थं वा न वा निरवकाशः स्यात् तस्य क्वापि अवकाशः एव न स्यात् एकत्र एकं ल वर्णम् आदाय तस्य अवकाशः अस्ति सः तस्मादपि यदि अयं लकारः वञ्चितः तर्हि तस्य निरवकाशः स्यात् निरवकाशत्वात् वैयर्थ्यं स्यात् अतः व्यर्थं सज्ञापयति यद् अत्र अयं लकारविधिः वकारविधेः अपवादविधिः वर्तते अथवा तुल्यबलविरोधे सति परत्वात् प्रवर्तते इत्यर्थः एवं किल अग्रे कथयति अतः अत्र लुवर्णस्य लकारः एव इत्यास्तां तावत् इति नाम अस्य लुवर्णस्य स्थाने लकारः एव भवति इति एतावान् विचारः अत्र अस्माभिः कृतः इति भवतु इति इत्यर्थः एवं सन्ति अत्र विचाराः समीचीनम् अतः एतावान् विशेषः वस्तुतः अधुना इको यणचि इति सूत्रगतः समाप्तिं गतः 18 होराः अपेक्षिताः सन्ति तत्र सिद्धान्तकौमुदीग्रन्थानुसारम् इको यणचि इति सूत्रं यदि पठनीयं परन्तु उत्तरोत्तरं यदि गमिष्यामः तर्हि तु इतोपि तत्र विस्तारः अपेक्षितः इतोपि कालः अपेक्षितः परन्तु आद्ये स्तरे तावत् एतावत्तु चिन्तनम् अपेक्षितमेव यदि एतावत् चिन्तनमपि दृढं कुर्मः तर्हि निश्चयेन उदग्रन्थेषु अपि सरलतया बुद्धिः प्रवर्तते क्लेशो न भवति परन्तु आधारभूताः मुख्याः विषयाः एव यदि अस्माकं सविधेन सन्ति तेषां परिचयः एव नास्ति तर्हि उदग्रन्थाः सिंहवत् दृश्यन्ते अथवा पर्वतवत् दृश्यन्ते परन्तु यदि आधारः दृढः वर्तते तर्हि पर्वतारोहणमपि तत्र एकं लघुकार्यम् इव दृश्यते अतः आधारः निर्मातव्यः अग्रे अग्रे विद्यासु प्रावीण्यञ्च प्राप्तव्यं तदर्थं स्थिरस्य मनसः नित्यस्य च तपसः अपेक्षा भवति अस्तु भवतु तत्तु भवन्तः श्रोतारः जानन्ति एव आचरन्तोपि सन्ति अतः तस्मिन् विषये बहु न वक्तव्यं परन्तु इत्थं मिथः मध्ये मध्ये स्मारं तत्र वक्तुः अपि श्रोतुः अपि विचारेषु शरीरे मनसि तत्र उत्साहः कश्चन जागृतः भवति तावदेव भवतु एतावान् विशेषः अस्माभिः अत्र लाकृतिशब्दविषये पठितः अत्र शब्दपरविप्रतिषेधविचारः अत्र विशेषेण अस्माभिः कृतः इदानीम् अग्रिमं सूत्रम् अस्माभिः प्रविश्यते तत्र अग्रिमं सूत्रं भवत्येवम् अनचिच इत्यस्य क्षेत्रे एव इदमपि सूत्रं भवति तत्र भवन्तः नाम इतः परमस्माभिः कानिचन सूत्राणि द्वित्वप्रकरणस्य
वर्तन्ते तत्र चिन्तनीयानि। तत्र अस्माभिः अधुनैव नाम इतः पूर्वं धात्रंश इत्यादिषु सर्वत्र अनचि च इत्यस्य प्रवृत्तिः खलु दृष्टा। अतः तत्र वस्तुतः द्वित्वविषयः इतः आरब्धः भवति। अष्टाध्याय्यां सूत्रक्रमः एवं वर्तते। अचोरहाभ्यां द्वे अनचि च, तदनन्तरं साक्षात् सूत्रं वर्तते नादिन्याक्रोशे पुत्रस्य, तदनन्तरं शरोचि त्रिप्रभृतिषु शाकटायनस्य सर्वत्र शाकल्यस्य दीर्घादाचार्याणां जनां झषि इत्यादीनि सूत्राणि अग्रे तत्र भवन्ति आरब्धानि। समीचीनम्। तत्र अग्रिमं सूत्रं गृह्णीमः। नादिन्याक्रोशे पुत्रस्य इति सूत्रस्य पदच्छेदः द्रष्टव्यः। नाम द्वित्वप्रकरणस्य एव इदं सूत्रं। कथं पदच्छेदः? तत्र प्रथमं पदं वर्तते न, अव्ययपदं वर्तते। आदिनी, आदिनी इति ईकारान्तं दृश्यते, परन्तु तत्र वस्तुतः सप्तमी विभक्तिः वर्तते। सप्तम्याः लुक् अत्र जातः वर्तते। सप्तम्याः लुक् विषयः अस्माकं कृते नाम सप्तम्याः लुग् विषयः अस्माकं कृते नास्ति नूतनः। अस्माभिः तत्र पूर्वमपि एषा लोपव्यवस्था श्रुता वर्तते। क्व अ अ इति सूत्रपठनवेलायाम् अस्य अह अ अ इति। अतः तत्र सूत्रमपि वैदिकं सूत्रमपि स्मृतमासीत्। तत्र सुपां सुलुक् पूर्वसवर्णाच्छेयाडाड्याया जालः, वेदेषु सुपां स्थाने एते एते आदेशाः क्रमशः भवन्ति। तच्च सूत्रं वैदिकप्रकरणे विस्तरेण पठिष्यते। अस्तु। एवं तर्हि आदिनी इत्यत्र आदिनी इति पृथगेव अत्र पदं वर्तते। तच्च सप्तमी विभक्तेः एकवचनान्तं पदं वर्तते। सप्तमी तत्र वर्तते। समीचीनं। सप्तमी अस्ति इति कृत्वा तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा अत्र उपतिष्ठते। सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य पूर्वस्य ज्ञेयम् इति च वयं पठितवन्तः स्मः विस्तरेण। समीचीनम्। ततः आक्रोशे इति पदमस्ति अग्रिमं। तच्च सप्तमी विभक्तेः एकवचनान्तं वर्तते। एषा निमित्तसप्तमी नास्ति। का? आक्रोशे। एषा विषयसप्तमी वर्तते। एषा निमित्तसप्तमी। निमित्तसप्तमी नाम तस्मिन् इति निर्दिष्टे पूर्वस्य। निमित्तसप्तमी नादिन्याम् इत्यत्रैव वर्तते। नाम नादिनी शब्दे परतः पूर्वं किमपि भविष्यति। किं भविष्यति तत्तु वक्ष्यते। आक्रोशे इत्यत्र तु विषयसप्तमी वर्तते। नाम आक्रोशे गम्यमाने। कथं ज्ञातम् आक्रोशे इत्यत्र विषयसप्तमी, नादिन्याम् इत्यत्र निमित्तसप्तमी इति चेत् व्याख्यानात् लक्ष्यं दृष्ट्वा, लक्ष्यस्य च द्रष्टारः के? महर्षयः। ते महर्षयः योगबलेन लक्ष्यं पुरतः कुर्वन्ति स्म। यद्यपि पतञ्जलेः पुरतः पाणिनिः नोपविष्टः स्यात् तस्य कृते स्वस्य सूत्रस्य स्वारस्यस्य बोधनाय, परन्तु पतञ्जलिः योगी। अतः योगबलात् अपरस्य योगिनः हृदयं जानाति। पतञ्जलेः अथवा पाणिनेः योगः तेषां तपः एव, नान्यत् किमपि। अस्तु। ततः अचोरहाभ्यां द्वे, व्याख्याम् अनुसरामः। कथयति पश्यन्तु बालमनोरमकारः। द्वे इत्यनुवर्तते। अर्थात् अचोरहाभ्यां द्वे इत्यतः द्वे इत्यस्य पदस्य अनुवर्तनं भवति इत्यर्थः। ततः यरोनुनासिकेनुनासिको वा इत्यतः यरः इति, नाम यथा अनचि च इत्यत्र अनुवर्तनं स्वीकृतं तद्वदत्रापि इत्यर्थः। अग्रे किं कथयति व्याख्याता? आदिनीति ञन्तं लुप्तसप्तमीकम् इति। आदिनीति यत्पदं वर्तते तद् ञन्तं वर्तते। कीदृशञ्च? लुप्तसप्तमीकं, नाम तत्र सप्तमी लुप्ता वर्तते इत्यर्थः।
एवञ्च तत्र सप्तम्याः लुकः तु चर्चा अस्माभिः कृता एव। अग्रे गच्छामः। आदिनि शब्दे परे पुत्रशब्दस्य अवयवः यः यर् तकारः नाम सूत्रार्थं सरलीकृत्य कथयन् अस्ति। यद्यपि मूले अपि वक्ष्यते परन्तु व्याख्याता इतोपि सरलीकृत्य कथयन् अस्ति। किं कथयति तत् पश्यन्तु। नाम आदिनि शब्दे परे कस्मात् परतः यदा आदिनि शब्दः भवति, पुत्र इति शब्दात् परतः यदा आदिनि शब्दः भवति। अन्यदपि पदमस्ति खलु सूत्रे, मया न उक्तं तद् पुत्रस्य इत्यपि अस्ति खलु। सूत्रार्थसमये तस्य स्मरणम् आगतम्, अन्यथा अहं तु त्यक्तवान् एव आसम्। चतुर्थं पदं किं वर्तते? पुत्रस्य षष्ठ्यन्तं वर्तते। अस्तु, आगच्छन्तु सूत्रार्थं प्रति व्याख्यायाम्। आदिनि शब्दे परे पुत्रशब्दस्य अवयवः यः यर्, एवं खलु। नाम पुत्रशब्दः अत्र प्रथमं नाम पूर्वपदत्वेन अपेक्षितः, परपदत्वेन अत्र आदिनि शब्दः अपेक्षितः। अतः तादृश आदिनि शब्दे परे पुत्रशब्दः यः वर्तते तस्य पुत्रशब्दस्य यः अवयवः वर्तते यर्, एवं खलु। यरोनुनासिके नुनासिको वा इत्यतः यर् स्वीकृतः। सः कः? तकारः। पुत्रशब्दस्य अवयवः कः? तकारः। तस्य न द्वित्वं, तस्य द्वित्वं न भवति इति, एवं खलु। नाम अनचिच इत्यस्य सूत्रस्य निषेधः अयम् इति भवन्तः बुद्धौ स्थापयन्तु। तेन यदुक्तं तदत्र न भवति इति, परन्तु अत्र निमित्तानि भिन्नानि सन्ति। आदिनि शब्दः परतः अपेक्षितः, ततः पूर्वं पुत्रशब्दः यः वर्तते तस्मिन् पुत्रशब्दे अनचिच इति सूत्रस्य प्रवृत्तिः न भवति इत्यर्थः। इतोपि एकं निमित्तं किम्? आक्रोशे गम्यमाने इत्यर्थः। आक्रोशः यदा विवक्षितः भवति, आक्रोशे गम्यमाने एव एषा व्यवस्था, नान्यथा, एवं खलु। आक्रोशो नाम तदेव कोपविशेषः, एवं किल। तत्र साक्षात् कोशगतः अर्थः अपि द्रष्टव्यः एकवारं। क्रोधाकर्तव्यनिश्चयः, तत्पर्यायः आक्षेपः, अभिषङ्गः, शापः इत्यादि। शापोपि अर्थः वर्तते आक्रोशस्य। अस्तु, तर्हि आक्रोशार्थे गम्यमाने एव एषः निषेधः इत्यर्थः। तदाह व्याख्याता कथयति, तदाह किमाह पुत्रशब्दस्येत्यादिना, नाम मूले सूत्रार्थमाह किमाह पश्यन्तु। तत्र पुत्रशब्दस्य न द्वे स्तः, नाम पुत्रशब्दस्य द्वे न भवतः। कदा? आदिनि शब्दे परे, नाम आदिनि इति शब्दः परतः भवति यदा पुत्रशब्दात्। आक्रोशे गम्यमाने, नाम आक्रोशः तत्र गम्यमानः स्यात्। क्रोधः जन्या काचित् प्रवृत्तिः आक्रोशः। अभिषङ्गः शापादयः, अभिषङ्गशापादयः ये अर्थः तस्य अधुनैव अस्माभिः क्वचित् कोशे दृष्टाः, शब्दकल्पद्रुमे दृष्टाः। अतः तादृशे अर्थे गम्यमाने अत्र पुत्रशब्दे यरो द्वे न स्तः, यरो द्वित्वं न भवति इत्यर्थः। समीचीनम्। अग्रे कथयति, पुत्रशब्दस्य अवयवस्य इत्यर्थः। पुत्रशब्दस्य इति उक्तवान् खलु, तत्र अवयवषष्ठी अस्ति इत्यर्थः। पुत्रस्य इति षष्ठीं श्रुत्वा भवन्तः तत्र अत्र तु षष्ठीस्थाने योगः इति उपतिष्ठते, परन्तु समग्रस्य पुत्रशब्दस्य द्वित्वनिषेधचर्चा नास्ति, परन्तु पुत्रशब्दस्य अवयवभूतः यः यर् तस्य द्वित्वादेशः भवति। तत्रापि स्थानी भवति, आदेशश्च भवति, तत्र द्वित्वादेशः भवति इत्यर्थः। नाम तस्य स्थाने रूपद्वयम् आगत्य तिष्ठति, यथा अस्माभिः शुद्ध्युपास्यः इत्यादिषु दृष्टमेव तद्वद् इत्यर्थः। एवं किल। अस्तु, उदाहरणे प्रविशामः। पुत्रादिनि त्वमसि पापे इति अस्ति उदाहरणम्। तत्र उदाहरणं साधनीयमस्ति। पुत्रादिनि, अग्रे रूपसिद्धिः वक्ष्यते, परन्तु अत्र आदौ यत् मुख्यं कार्यमस्ति तद् अधुनैव वदामि भवतां कृते।
अत्र पुत्रशब्दात् आदिनी शब्दः परतः वर्तते। सवर्णदीर्घसन्धिं विधाय पुत्रादिनी इति रूपं सिद्धं वर्तते अत्र। तर्हि पुत्र इत्यत्र पश्यन्तु, अचः परस्य कः अस्ति अच? पकारोत्तरवर्ती उकारः। यथा सुधी इत्यत्र सकारोत्तरवर्ती उकारः अच आसीत् खलु, तद्वदत्रापि स्थितिः वर्तते। पकारोत्तरवर्ती यः उकारः वर्तते तस्मात् परस्य नाम तस्मात् उकारात् परस्य यरः नाम त्रा इत्यत्र वर्तते यः रेफः तस्य द्वे वा स्तः नाम द्वित्वं भवति विकल्पेन। कदा? आदिनी शब्दे परतः। आदिनी इति शब्दः यदा परतः भवति तदा। क्षन्तव्य अनचि च इत्यस्य कृते तु आदिनी शब्दस्य अपेक्षा एव नास्ति। अहम् अत्र आदौ अनचि च इत्यस्य प्रवृत्तिं दर्शयितुं गतवान्। न अचः परस्य यरः न पू इत्यत्र वर्तते यः उकारः, तस्मात् परः यर्कः तकारः खलु। तकारः यर् प्रत्याहारेऽन्तर् भवत्येव। तस्य द्वित्वं स्यात् न तु अचि। ततः परतः अच अपि नास्ति, ततः परतः तु रेफः अस्ति, एवं खलु। न तु अचि इत्युक्तम्। अतः अनचि च इत्यनेन द्वित्वं प्राप्तं, परन्तु नादिन्याक्रोशे पुत्रस्य पुत्रस्य अवयवभूतः यः यर् तस्य स्थाने द्वित्वं न कदा? यदा आदिनी शब्दः परतः भवति। अतः अस्मिन् उदाहरणे यरः यररूपिणः अथवा तकाररूपिणः यरः अत्र द्वित्वं न भवति। अतः पुत्रादिनी त्वमसि पापे इत्यत्र एकतकारयुक्तः एव प्रयोगः साधुः इत्यर्थः। समीचीनम्, एवं खलु। इति तु नाम अत्र आक्रोशोऽपि गम्यमानः वर्तते। पश्यन्तु, पुत्रादिनी त्वमसि पापे इति नाम कैश्चित् अथवा काभिश्चित् काञ्चित् प्रति स्वकीयः आक्रोशः प्रकटितः वर्तते, कोपः प्रकटितः वर्तते इत्यर्थः। एवं खलु। अग्रे तत्र इदानीम् अस्य रूपसिद्धिविषये काचित् चर्चा क्रियमाणा वर्तते व्याख्यात्रा। तत्र अवधानं कर्तव्यं। किं कथयति? पुत्रान् अत्तुं शीलम् अस्याः पुत्रादिनी इति। पुत्रादिनी का भवति? नाम पुत्रान् अत्तुं यस्याः शीलं, यस्याः स्वभावः भवति, सा पुत्रादिनी भवति इति। कथं रूपसिद्धिः? तत्र पुत्रशस्, पुत्रान् इत्यत्र द्वितीया विभक्तिः अस्ति खलु, अतः बहुवचने एवं तत्र विग्रहः कर्तव्यः। पुत्रशस् अद् णिनिः। णिनि प्रत्ययः केन सूत्रेण भवति? तत्र किञ्चिदग्रे उक्तवान्, पश्यन्तु व्याख्यायां। सुप्यजातौ णि इति णिनिः। कृदन्तेषु पठिष्यामः वयं। सुप्यजातौ णिनिस्ताच्छील्ये इत्यनेन णिनि प्रत्ययः भवति। अतः पुत्रशस् अद्भक्षणे इति धातुः भवति। कः धातुः? आदिनी इत्यत्र मूलधातुः कः? अद्भक्षणे इति धातुः। अद् इति धातोः णिनि प्रत्ययः। णिनि इत्यस्य इन् अवशिष्यते। णिनि इति णित् अतः अतुपधायाः इत्यनेन अद् इति धातोः उपधावर्णः यः वर्तते अकारः, तस्य वृद्धिः भवति। तत्स्थाने आवर्णः आगच्छति। अतः तत्र किं भवति चेत्, स्थितिः का लभ्यते चेत् तत्र प्रातिपदिकसंज्ञा भवति। नाम णिनि सति आदौ क्रमः कः? आदौ अत्र तदेव समासः भवति। उपपदमतिङ् इत्यनेन उपपदसमासः अत्र वर्तते। प्रातिपदिकसंज्ञासु लुक् किं लभ्यते अस्माकं सविधे? पुत्र आद् इन् मेलनेन पुत्रादिन् इति मूलशब्दः सिद्धः भवति नकारान्तः। पुत्रादिन् णिनि इत्यस्य इन् अवशिष्यते। अतः अस्य इन्नन्तत्वम् अथवा नकारान्तत्वं लभ्यते इत्यर्थः। ततः अग्रे ऋन्नेभ्यो ङीप् इति ङीप् नाम ऋन्नेभ्यो ङीप् इति स्त्रीप्रत्ययप्रकरणे एकं सूत्रं पठिष्यते। तेन उच्यते नकारान्तेभ्यः प्रातिपदिकेभ्यः स्त्रीत्वविवक्षायां ङीप् प्रत्ययो भवति इत्यर्थः। एवं खलु। अतः ऋन्नेभ्यः ङीप् इत्यनेन ङीप् भवति।
पुत्रादिनी इति लभ्यते। सुप्रत्ययः आयाति, तस्य हल्ङ्यादिना इत्यादिसूत्रेण लोपः भवति, पुत्रादिनी इति रूपं लभ्यते इति तस्य रूपसिद्धिः उक्ता। अग्रे कथयति, हे पापे त्वं पुत्रादिनीत्यन्वयः इति। हे पापे नाम पापम् अस्याः अस्ति इति पापा तत्र मतुबर्थे अच् प्रत्ययः भवति, तद् वयम् अग्रे पठिष्यामः। पापशब्दादपि तद् भवितुम् अर्हति। नाम पापः कोऽर्थः? यस्मिन् पापम् अस्ति सः पापः, स्त्रीलिङ्गे पापा। अपि च यत्र मतुवर्थः न भवति तत्र तु पापशब्दः नपुंसकलिङ्गे एव। पापं पापी इत्यपि भवति, इनि प्रत्ययोपि भवति। अतः एते सर्वेपि प्रयोगाः किञ्चिदिव अर्थान्तरेण तत्र साधुत्वं भजन्ते। पापः, पापा, पापी, पापिनी सरलः समानः एव अर्थः। पापं किञ्चित् भिन्नं। पापं साक्षात् पापमेव, पापी, पापा, पापाः एते शब्दाः येषु पापं भवति ते इत्यर्थः। कृदन्तेषु पठिष्यते विस्तरेण, चिन्ता मास्तु। अतः पापे नाम हे पापे त्वं पुत्रादिनी असि। पुत्रादिनी त्वमसि पापे। उदाहरणे तत्र त्वम् इति युष्मच्छब्दस्य प्रथमाविभक्तेः एकवचनं भवति, वयं जानीमः। असि इति अस् भुवि इति धातोः तत्र लट् लकारे प्रथमपुरुषे एकवचने रूपं भवति असि। अग्रे कथयति, नाम त्वं पुत्रादिनीत्यन्वयः नाम त्वं पुत्रादिनी असि पापे इति अन्वयः उदाहरणे ज्ञातव्यः इत्यर्थः। अग्रे कथयति, पुत्रघातिनीत्यर्थः नाम त्वं पुत्रघातिनी वर्तते, पुत्रस्य हननस्य कर्त्री वर्तते इत्यर्थः। अग्रे कथयति, ईदृशाक्रोशस्य प्रायेण स्त्रीषु एव सम्भवात् सूत्रे आदिनी इति ण्यन्तमेव विवक्षितम् इति हरदत्तः। महान् ग्रन्थः व्याकरणस्य काशिकाग्रन्थः। वस्तुतः तादृशः ग्रन्थः यं ग्रन्थं वयम् अपठित्वा कौमुद्याः स्वारस्यं वस्तुतः नावगन्तुं शक्नुमः। क्वचित् यः सिद्धान्तः भाष्येऽपि नोक्तः भवति तादृशं रिसर्चेबल् वर्क् कृत्वा अस्माकं कृते आनीय ददाति काशिकाकारः। तादृशेषु स्थलेषु च एते नव्याः काशिकाकारस्य पुरतः अपि नतमस्तकाः भवन्ति। तादृशस्य महान् पुरुषस्य काशिकाकारस्य द्वौ जनौ आस्तां तौ वामनजयादित्यौ। तयोः तत्र उद्धरणानि एतेन ग्रन्थकारेण स्वयमपि दीयन्ते, व्याख्यातृभिः अपि दीयन्ते। यद्यपि अग्रिमेषु प्रकरणेषु तादृशाः विचाराः बहवः आगमिष्यन्ति, एकः न, प्रायः कौमुद्याः ग्रन्थान्तं यावदपि काशिकासम्बन्धाः विचाराः आगच्छन्तः एव भविष्यन्ति। अतः तत्र क्वचित् एतैः नव्यैः खण्डनमपि कृतं वर्तते, यत्र अपेक्षा वर्तते तत्र काशिकाकारमतं स्वीकृतमपि वर्तते। प्राधान्येन तस्य मतानि स्वीकृतानि एव सन्ति, परन्तु एतदवश्यं स्मर्तव्यं, कौमुदी यदि पुरतः वर्तते तत्र काशिकाकारणम् अस्ति। दीक्षितादयः पाण्डित्यं प्राप्तवन्तः तत्र काशिकाकारणं भवति। काशिका एव वस्तुतः वास्तविकी कौमुदी अस्ति यदि वयं पश्यामः। तत् उत्तरोत्तरं भवताम् अनुभवैः सोऽपि विषयः सिद्धः भविष्यति। अस्तु, कुतः काशिकाप्रसङ्गः आरब्धः नाम तस्य महान् व्याख्याता कश्चन वर्तते हरदत्तः। तेन तस्य अतीव प्रसिद्धा काचित् व्याकरणलोके व्याख्या अस्ति पदमञ्जरी इति। पदमञ्जरी इति काशिकाग्रन्थस्य व्याख्या वर्तते, विदुषा हरदत्तेन लिखिता। हरदत्तः व्याकरणनक्षत्रेषु मूर्धन्यः विद्वान्। व्याकरणगगने देदीप्यमानं नक्षत्रमेव विलसति। तर्हि
अस्तु, अत्र मतस्य या चर्चा वर्तते तां चर्चां वयम् अग्रिमे पाठे करिष्यामः। सद्यः अत्रैव उपसंहारः क्रियते। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।